श्रीनन्दी एकविंशतिनामावलिः। ॐ नन्दीशाय नमः, नन्दीश्वराय नमः, नन्दीपुरनायकाय नमः, ॐ नन्दिनीषणाय नमः, ॐ नन्दीपुष्पप्रियाय नमः, ॐ नन्दीपत्राय नमः, नन्दीनक्षत्राय नमः, नन्दीज्वालाय नमः, नन्दिवेषधराय नमः, नन्दीसुप्राय नमः, नन्दीनाद्याय नमः, नन्दीनागरञ्जिताय नमः, नन्दीगात्राय नमः, नन्दीदलप्रियाय नमः, नन्दीविश्वाय नमः, नन्दीनादहस्ताय नमः, नन्दीशास्त्रविशारदाय नमः, नन्दीरूपाय नमः, नन्दीरूपविवर्जिताय नमः, नन्दीनारायणप्रियाय नमः, नारङ्गफलप्रियाय नमः इति श्रीशान्तमहर्षिविरचितः नन्दी एकविंशतिनामावलिः सम्पूर्णं श्रीकृष्णार्पणमस्तु। सन्मङ्गलानि भवन्तु।